छात्राः कल्याणमस्तु। पूर्वे भाषितः मया कारकं, क्रियान्वयित्वं, कारकत्वं। सम्प्रति स्वतन्त्रः कर्ता, क्रिया संपादकः कर्ता। वाक्ये कर्ता स्वतन्त्रः भवति। क्रियायां स्वातन्त्र्येण विवक्षितो अर्थः कर्ता स्यात्। तात्पर्यं क्रियायाः प्रधानभूतकारकः कर्ता भवति। वाक्ये कर्ता स्वतन्त्रः भवति। यथा देवदत्तः गृहं गच्छति। अस्मिन् वाक्ये देवदत्तः कर्ता अस्ति। सः किमपि कर्तुं समर्थः अस्ति। देवदत्तः गच्छति, देवदत्तः पठति, हसति वा। देवदत्तः क्रियासम्पादकः प्रधानभूतश्चास्ति अत्र। स्वतन्त्रः कर्ता, कर्ताकारके कर्तरि प्रथमा सूत्रेण प्रथमा विभक्तिः भवति। कर्तरि प्रथमा, कर्तरि कर्ताकारके प्रथमा प्रथमा विभक्तिः। तात्पर्यं कर्ताकारके प्रथमा विभक्तिः भवति। तथा च प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा, अपि च संबोधने च यथा उच्चैः नीचैः रामः, कृष्णः, श्रीः, तटः, तटी, तटम् एतावतेषु अर्थेषु शब्देषु प्रथमा विभक्तिः स्यात्। उच्चैः नीचैः पदम् अव्ययमस्ति। अव्यये अपि प्रथमा विभक्तिः भवति। सर्वासु विभक्तिषु लिंगेषु यस्य रूपं यथावत् भवति तत् अव्ययं, यत् न व्ययं तदव्ययम्। हे राम, हे लते संबोधनार्थस्ति आदयः। कर्तुरीप्सितमं कर्म। कर्मकारकस्य परिभाषा अस्ति कर्तुरीप्सितमं कर्म। कर्तुः ईप्सितमं कारकं कर्मसंज्ञकः स्यात्। कर्तुरीप्सितमं कर्म। कर्तुः क्रियया आप्तुम् इष्टतमं कारकं कर्मसंज्ञकः स्यात्। यथा देवदत्तः ओदनं पचति। देवदत्तः ओदनं पचति। ओदनं पचति। कर्तुः स्वक्रिया माध्यमेन यं विशेषरूपेण प्राप्तुम् इच्छति स कर्म कारकम्। देवदत्तः ओदनं पचति। अत्र कारकपदं देवदत्तः अस्ति। पचति क्रिया, ओदनं कर्मकारकम्। देवदत्तः पचति क्रिया माध्यमेन ओदनं निर्मातुम् इच्छति। देवदत्तः किमपि कर्तुं समर्थः अस्ति। अत्र देवदत्तः पुस्तकं पठति, अतएव देवदत्तः कर्ता, किन्तु ओदनं कर्मकारकम् अस्ति। पाकक्रिया देवदत्तः अत्यंत इष्टभूतं ओदनं विशेषरूपेण प्राप्तुम् इच्छति,
अतएव ओदनं कर्मसंज्ञकः। ततः कर्मणि द्वितीया। कर्मणि द्वितीया। कर्मणि कर्मकारके द्वितीया द्वितीया विभक्तिः भवति। कर्मकारके द्वितीया विभक्तिः भवति। अनुक्ते कर्मणि द्वितीया स्यात्। कर्मणि द्वितीया अनुक्ते कर्मणि। अनुक्ते न उक्ते अप्रधाने वा अनभिहिते इत्यस्य अत्र अधिकारः अस्ति। अभिहिते न अभिहिते अनभिहिते। अनभिहिते तात्पर्यम् अनुक्ते न उक्ते अप्रधानं वा। अत्र अभिहिते तात्पर्यं यो प्रधानं नास्ति। कर्तृवाच्ये कर्म अप्रधानं भवति, किन्तु कर्मवाच्ये कर्म प्रधानं भवति। तो अतः कर्मणि द्वितीया इत्यनेन अनुक्ते कर्मणि द्वितीया स्यात्। यथा हरिं भजति। हरिं भजति। कोऽपि जनः हरिं भजति। हरिं द्वितीयान्तपदम् अस्ति। अत्र द्वितीया विभक्तिः अस्ति। इदं कर्तृवाच्यस्य वाक्यम्। अत्र कर्म हरिम् अस्ति। यत् अनुक्तम् अस्ति तस्मिन् द्वितीया विभक्ति। द्वितीयम् उदाहरणं पश्यतु भवान्। लक्ष्मी हरिं सेवते। इदं वाक्यं कर्तृवाच्यस्य, किन्तु लक्ष्म्या हरिः सेव्यते कर्मवाच्यस्य उदाहरणं। कर्तृवाच्ये कर्ता प्रधानं भवति, कर्म हरि अप्रधानम् अस्ति। अप्रधानत्वेन हरिपदे द्वितीया विभक्तिः। किन्तु कर्मवाच्ये यत्र कर्ता अप्रधानं भवति, कर्ताकारकम् अप्रधानं भवति, तत्र कर्तरि तृतीया, किन्तु कर्मणि प्रथमा भवति। सम्प्रति अन्यं सूत्रम् अकथितं च, न कथितम् अकथितं च, चकार अकथितं च अपादानादि विशेषैः अविवक्षितं कारकं कर्मसंज्ञं स्यात्। अपादानादि विशेषैः वाक्ये कर्ता कारके। अत्र वाक्ये अपादानादि कारकस्य प्रयोगः सम्भवति। अत्र वाक्ये अपादानादि प्रयोगः कारकस्य सम्भवति, किन्तु वक्ता तस्य प्रयोगः कर्तुं न इच्छति। अपादानादि कारकस्य प्रयोगं कर्तुं कर्ता समर्थः अस्ति, किन्तु सः अपादानादि कारकस्य प्रयोगं कर्तुं न इच्छति। तत्र कर्मकारकं भवति। एतत् कर्म अकथितं कर्म कथ्यते। अस्मिन् स्थाने अकथितं च सूत्रं प्रवृत्तं भवति। अस्मिन्नेव स्थाने यथा दुह याच पच दंड रुध प्रच्छ ची ब्रू सास मथ मुष नी ह्री कृष वह एते षोडश धातवः द्विकर्मकाः भवन्ति। एतासां क्रियाणां प्रयोगे कथित कर्म व्यतिरिक्तम् अकथितं
कर्म अपि भवति। एतासां क्रियाणां प्रयोगे दुह्यादि प्रयोगे एतासां क्रियाणां द्विकर्मकाः सन्ति। यथा गोः दोग्धि पयः। गोः दोग्धि पयः। अत्र गोः पदे पंचमी विभक्ति, पयः द्वितीयान्तम्। किंतु कर्ता यदि अपादानादि विभक्ति युक्तः गोः पदस्य प्रयोगं कर्तुं न इच्छति, ततः गो स्थाने द्वितीया विभक्ति दत्वा गां दोग्धि पयः। गां दोग्धि पयः। इदमपि वाक्यं संभवति। इदमपि वाक्यं संभवति। वक्ता समर्थः अस्ति द्वितीया विभक्तेः प्रयोगं कर्तुं। यथा अपि च बलेः याचते वसुधां। बलेः याचते वसुधां। बलेः स्थाने बलिं कर्तुं समर्थः अस्ति। तण्डुलैः ओदनं पचति। तण्डुलैः ओदनं पचति। तण्डुलैः स्थाने तण्डुलान् अपि सम्भवति। अकथितं च सूत्रेण विहिता कर्मसंज्ञा अर्थनिबन्धना भवति। अकथितं च सूत्रेण विहिता कर्मसंज्ञा अर्थनिबन्धना भवति। अर्थात् दुह्यादेः धातोः सदृशे अन्य धातुयोगे अपि कर्मसंज्ञा भवितुम् अर्हति। यथा बलिं भिक्षते वसुधां। बलिं भिक्षते वसुधां। बलिं अपि बलेः याचते वसुधां स्थाने बलिं भिक्षते वसुधां। याचते स्थाने भिक्षते। मानवकं धर्मं ब्रूते स्थाने मानवकं धर्मं भासते, अभिधत्ते, वक्ते वा प्रयोगं कर्तुं शक्यते। इत्यलम् अन्येद्युः द्वितीया विभक्तेः अन्यान्य प्रयोगान् वयं द्रक्ष्यामः।